्रताङ्गरा च वरणा पद्मनेत्र सुहाचवदना वन्ता कोपे चवारा दण्डकमण्डलो धराङ्कराशक त्रैगुण्यरयिता पालका विश्वरायका भक्तवत्सरा कलियुगे श्री स्वामी समरता समरतावता हृदारत पामा ब्रह्मानन्दं परमसुखदम् केवल ज्ञानमूर्ति द्वन्द्वादितं गगनसदृशं तत्त्वमशलमलं सर्वदे साक्षिभूतं बाबाचितं त्रिगुणरहितं सद्गुरुं नमामि गुरु गुरुरविष्णो गुरुरदेवो महेश्वर गुरु साक्षात् वरा ब्रह्मा तस्मै श्री गुरवे नमः हरि ओं सहस्र ग्ने प्रतिष्ठम् आजं पवित्रं परमं स्नानात् दे प्र श्री सद्गुरु स्वामी समर्च महाराजे वदाव्यो नमः मृतास्नानं समर्पयामि मृतास्नानान्तरेण शुद्धो दत स्नानम् समर्पयामि सकल पूजात् सर्व उपचारात् कंजा पुष्प समर्पया मे शेष उपचाराथे प्रार्थना पूर्वक नमस्कारम करो मे ओम मधु

नमो गणपते नमो ब्रमद नमस्ते सुलमोदरा हे कंधा विघनाशिने शिवसूताय श्रीवमूर्ते नमो नम गुण ब्रमा परीमहे कन्न स्वामी प्रचोदया श्री सद्गुरु स्वामी समर्तमाराजदेवताव्यो नमः मन्त्रपुष्पाञ्जलि समर्पयामि सद्गुरु स्वामी समर्तमाराज देवताव्यो नमः प्रार्थनापूर्वाक् नमस्कारं करोमि हरिः ओं तत्स हरिः ओं तत्स हरि ओं तत्स